अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्री रामचन्द्रगर्भणे नमो नमः। चूडामणीकृतनिधौ वलयकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। आत्मविषये आत्मनिरूपणविषये अस्माभिः दृष्टम् आसीत्। यथा चार्वाकैः उक्तम् आत्मा शरीरमिति इन्द्रियमिति, एतत् सर्वं तु अस्माभिः नैयायिकमतेन निराकृतम् आसीत्। तदनन्तरं क्षणिकविज्ञानमिति बौद्धमतेन यदुक्तं तदपि निराकृतम् आसीत्। तदनन्तरं नित्यविज्ञानमिति अद्वैतवादिना किमुक्तं तदपि निराकृतम् आसीत्। तदनन्तरं साङ्ख्यमतप्रतिपादकं प्रकृतिकर्त्री चेतनः पुरुषः इत्यादिकमपि निराकृतम् आसीत्। तदनन्तरम् इदानीम् आत्मविषये अवशिष्टं किञ्चित् वदति ग्रन्थकारः विश्वनाथपञ्चाननः। कथम् इत्युक्ते धर्माधर्माश्रयोध्यक्षः विशेषगुणयोगतः इत्यतः अयम् आत्मा धर्म अधर्मस्य आश्रयः। आत्मा समवायसम्बन्धेन धर्मस्य अधर्मस्य च आश्रयः भवति। स च किं भवति, विशेषगुणयोगतः अध्यक्षः भवति। विशेषगुणानां सम्बन्धतः, योगतः इत्युक्ते सम्बन्धतः, अध्यक्षः इत्युक्ते मानसप्रत्यक्षविषयः अपि भवति इति। तदानीं प्रवृत्त्यादि अनुमेयं रथगत्यैव सारथिः। अयम् इत्युक्ते अयम् आत्मा प्रवृत्त्यादिना इति चेष्टादिना अनुमेयः भवति। अनुमानरूपेण साधनीयः भवति, अनुमेयः भवति। यदा रथगत्या सारथिः अनुमीयते तदैव अयम् आत्मा अपि प्रवृत्त्यादिना अनुमीयते इति अस्माभिः स्वीकरणीयं वर्तते। यदा अहङ्कारस्य आश्रयः अयम् इत्युक्ते अयम् आत्मा अहङ्कारस्य, अहङ्कारं ते अहमिति भावः वर्तते खलु। अहं सुखी, अहं दुःखी, अहं द्वेष्मि, अहं करोमि, सर्वमपि वर्तते खलु। तेषाम् अहङ्कारस्य, तादृश अहङ्कारस्य आश्रयविषयः अयं भवति। मनोमात्रस्य गोचरः अयम् आत्मा मनोमात्रेण एव गोचरः भवति, न तु अन्य इन्द्रियैः चक्षुरादिना गोचरः भवति इति उक्तं। तदेव इदानीं पश्यामः। आत्मा समवायसम्बन्धेन धर्मस्य अधर्मस्य च आश्रयः भवति इति उक्तं। स च आत्मा किं भवति, विशेषगुणानां सम्बन्धतः अध्यक्षः मानसप्रत्यक्षमिति। विशेषगुणाः इत्युक्ते आत्मनः विशेषगुणाः इति अस्माभिः पठितमेव आसीत् खलु। ज्ञानसुखादयः, ज्ञानं सुखं दुःखम् इच्छा, एतत् सर्वमपि विशेषगुणाः इति पठितमेव अस्ति खलु। तेषां विशेषगुणानां सम्बन्धः मानसप्रत्यक्षविषयः, मनसा प्रत्यक्षकरणीयविषयः भवति, आत्मा भवति। अयम् आत्मा तु गमनादिक्रिया अनुकूलप्रत्यक्षेण प्रयत्नेन अनुमतिविषयः भवति। यदा रथस्य गत्या सारथिः अनुमतिविषयः भवति, तदैव आत्मापि शरीरगत्या, शरीरेषु प्रवृत्तिः भवति खलु चेष्टादिकं, तेन अनुमतिविषयः भवति। आत्मा तु अहमिति प्रतीतेः विषयः भवति। मन इन्द्रियमात्रस्य गोचरः भवति आत्मनः प्रत्यक्षविषयः। गोचरः इत्युक्ते प्रत्यक्षविषयः भवति। विभुः व्यापकः च भवति, विभुः व्यापकः च भवति आत्मा इत्युक्ते। तदा बुद्धि सुख दुःखेच्छादि चतुर्दशगुणवांश्च इदानीम् उच्यते। विभुः बुद्ध्यादिगुणवान्, विभुः इत्युक्ते व्यापकः, व्यापकत्वमपि वर्तते। विभुः इत्युक्ते व्यापकः एव नास्ति, अत्र परममहत्परिमाणवान् इत्यपि स्वीक्रियते। बुद्ध्यादिगुणवान् आत्मनि वर्तते इति तत्र उच्यते। धर्माधर्माश्रयः इति, धर्मस्य अधर्मस्य च समवायेन आश्रयः आत्मा भवति इति उक्तं खलु। तदा उक्तं चेत् धर्माधर्मत्वे, तदा विश्वनाथपञ्चाननैः अत्र दोषम् उत्थापितम् आसीत्। किमिति, यदि धर्माधर्माश्रयत्वे देहान्तरे कृतकर्मणां देहान्तरावच्छेदेन तत् फलं सुखस्य वा दुःखस्य वा तत् अनुभवः एवं विधया न भवति इति।
विशेषगुणस्य अदृष्टस्य सम्बन्धेन आत्मनः प्रत्यक्षं नास्ति इति कारणात् तत्र किमुक्तं योग्यविशेषगुणः इति उक्तं। विशेषगुणयोग्यतः इत्युक्ते योग्यविशेषगुणः इति स्वीकरणीयं भवति। योग्यविशेषगुणस्य तदा ज्ञानसुखादेः ज्ञानसुखादेः इत्युक्ते ज्ञानं सुखम् इत्यादिकं तेषां ज्ञानसुखादेः सम्बन्धेन आत्मनः मानसप्रत्यक्षं भवति इति। तदैव ज्ञानसुखादेः सम्बन्धेन आत्मनः प्रत्यक्षत्वं सम्भवति, न तु अन्यथा इत्युक्ते अन्यथा विशेषगुणसम्बन्धं विना तु मानसप्रत्यक्षः कदापि न भवति। यदि अहं जाने, अहं करोमि इत्यादि प्रतीतयः वर्तन्ते खलु, तत्प्रतीतिः कथं भवति इत्युक्ते तत्तद्गुणनिष्ठप्रकारता निरूपिता समवाय अवच्छिन्न आत्मनिष्ठविशेषिताका भवति। तादृशविशेषः आत्मा वर्तते खलु, विशेष्यतया आत्मा विषयः भवति। परदेहादौ प्रवृत्त्या इति परदेहादौ प्रवृत्तिः इत्यत्र आत्मनः आत्ममानसप्रत्यक्षं भवति इति अस्माभिः उक्तमेव। अस्माकम् आत्मनि मानसप्रत्यक्षः भवति, आत्मा मानसप्रत्यक्षः भवति, सर्वमपि तत्र प्रत्यक्षः इत्युक्ते परकीय आत्मना परदेहादौ यत् प्रवृत्त्या तदा आत्मा कथं स्वीक्रियते, कथं प्रत्यक्षः भवति इत्युक्ते प्रवृत्त्यादिना अयम् आत्मा परदेहादौ प्रवृत्त्यादिना, प्रवृत्ति इत्युक्ते चेष्टया, अनुमीयते इत्युक्ते अनुमानं क्रियते। परकीयशरीरम् अवच्छेदकतासम्बन्धेन प्रयत्नवत् चेष्टावत्वात् मच्शरीरवत् इति अनुमानः स्वीक्रियते। परकीयशरीरं तत्र पक्षः अवच्छेदकतासम्बन्धं प्रयत्नवत् इति प्रयत्नवत् साध्यं, चेष्टावत्वात् इति तत्र हेतुः। यदा मच्शरीरवत् इति अस्माकं दृष्टान्तम् अस्ति। अत्र चेष्टा इत्युक्ते किं भवति, अस्माभिः पठितमेव, हिताहितप्राप्ति परिहार अनुकूलक्रिया चेष्टा भवति। हितम् अहितं, हितं मम स्यात् अहितं न स्यात् इति प्राप्त्यर्थं परिहारार्थं यत् क्रिया क्रियते तत् चेष्टा भवति। यद्यपि तदकर्मचेष्टा भवति वा इत्युक्ते न भवति, तथापि तेन कर्मणा सारथिः यदा अनुमीयते तदा चेष्टात्मककर्मणा परात्मा इत्युक्ते परकीय आत्मा अपि अनुमीयते। चेष्टायाः प्रवृत्तिज्ञानजनकत्वे परकीयशरीरम् आत्माधिष्ठितं तद्गुणप्रयत्नवत्वात् इति अनुमानेन आत्मा सिद्ध्यति। परकीयशरीरं पक्षः आत्माधिष्ठितम् इति साधनीयं, तद्गुणप्रयत्नवत्वात् इति हेतुः, तेन अनुमानेन आत्मा सिद्ध्यति। यदि पक्षे रथः वर्तते चेत् चेष्टावत्वहेतुः तत्र स्वरूपासिद्धिः खलु इत्युक्ते अतः अत्र प्रवृत्तिपदं लक्षणया प्रवृत्तिजन्य गमनात्मकक्रियापरं ग्राह्यं भवति। तेन गत्यात्मकेन रथकर्मणा सारथिः अनुमीयते। तदा देहे ज्ञान इच्छा यत्नादीनां देहे अभावस्य उक्तप्रायत्वात्, देहे ज्ञान इच्छादि इच्छा प्रयत्नादीनाम् अभावात्, देहे नास्ति इति खलु, तेषां तु आत्मनः विशेषगुणाः इत्येव खलु उक्तम्, उक्तप्रायत्वात् चेष्टायाश्च प्रयत्नसाध्यत्वात् चेष्टायाः प्रयत्नवान् आत्मा इति अनुमीयते, अनुमानं क्रियते इति भवति। अत्र दृष्टान्तं रथेति इति। रथे अत्रापि रथः प्रयत्नवत् सारथ्यधिष्ठितः अनुकूलक्रियावत्वात् इत्यपि अस्माकम् अनुमानं कर्तुं शक्यते। तत्रापि यद्यपि रथकर्म चेष्टा न भवति चेदपि तदापि तेन कर्मणा सारथिः यदा अनुमीयते तदा चेष्टात्मकेन कर्मणा परमात्मा अनुमीयते इति। अहमिति प्रतीतिविषयः आत्मावेव, शरीरादिः न। इदानीम् अहङ्कारस्येति, अहङ्कारः अहमिति प्रत्ययः, तस्य आश्रयः विषयः आत्मा एव, न शरीरादिषु अहङ्कारः नास्ति। एवं पूर्वमेव उक्तं, शरीरे न तु चैतन्यम् इति उक्तं खलु।
तत्र व्यभिचारतः मृतशरीरे भवति इति कारणात् मनः यदि मनः इत्युक्ते मनोभिन्न इन्द्रियजन्य प्रत्यक्ष अविषयः मानस प्रत्यक्ष विषयश्च इत्यर्थः इत्युक्तं तत्र तदा किमुक्तम् अहमिति प्रतीतिविषयः आत्मा भवति शरीरः न भवति मनोभिन्न इन्द्रियजन्य प्रत्यक्ष विषयत्वं भवति वा इत्युक्ते न भवति मनोजन्य प्रत्यक्ष निरूपित लौकिक विषयता शून्यते सति मानसत्वावच्छिन्न निरूपित लौकिक विषयतावान् भवति अयम् आत्मा रूपाद्यभावेन इन्द्रियान्तर अयोग्यत्वात् रूपस्पर्शादिकं किमपि नास्ति खलु रूपादिकं नास्ति चेत् तत्र त्वचा न गृह्यते चक्षुषा न गृह्यते स्पर्शः नास्ति चेत् त्वचा न गृह्यते एवं रूपाद्यभावात् इन्द्रियान्तर अयोग्यत्वात् अन्ये इन्द्रियैः ग्रहीतुं न शक्यते अयोग्यत्वं तत्र वर्तते अतः मनसा एव गृह्यते विभुः इति विभुः इत्युक्ते विभुत्वं परममहत्परिमाणत्वम् इति तच्च पूर्वमुक्तमपि स्पष्टार्थम् उक्तं पूर्वमेव अस्माकं कालखात्मदिशां सर्वगतत्वं परमं महत् इति कारिकायाम् उक्तं काल ख आत्मदिशां तु सर्वगतत्वं परममहत्परिमाणमपि उक्तं तच्च पूर्वमुक्तमपि स्पष्टार्थम् इदानीम् उक्तं तदेव बुद्ध्यादि इति बुद्ध्यादि इत्युक्ते बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्म अधर्म संस्कार संख्या परिमाण पृथक्त्व संयोग विभागाः ये चतुर्दश बुद्ध्यादीनां गुणाः वर्तते बुद्धिगुणाः वर्तते बुद्धि सुख दुःखेच्छादयः चतुर्दशगुणाः पूर्वमुक्ताः वेदितव्याः पूर्वमुक्तं खलु कारिकायां बुद्ध्यादिषट्कं संख्यादिपञ्चकं भावना तदा धर्माधर्मौ गुणाश्चैते ह्यात्मनः स्युत् चतुर्दश इत्युक्तं खलु तदेव बुद्धेः चतुर्दशगुणाः एवं वेदितव्याः अस्माभिः ज्ञातव्याः वर्तते धन्यवादाः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।